दोस्तों नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च वक्रतुंड महाकाय सूर्यकोटि समप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शुद्धवालः सर्वशुद्धवालः मणिवालस्तनाश्विनः श्वेतः श्वेताक्षो गुणस्ते रुद्राय पशुपतये कर्णाजामावलिप्ता रौद्रानभूरूपाः पार्जन्याः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः काराय महाबलाय नमः बलप्रमथनाय नमः सर्वभूतशमनाय नमः मनोन्मनाय नमः अघोरेभ्यो खगोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शान्तसदाशिवेभ्यो नमो नमः नैवेद्यं च निवेदयामि प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा आराद्रिपार्दिवग्ं रजः पितुर्वायुधामपि दिवः सदाघोषि बृहद्दिवि तिष्ठस आद्विखं वर्तते तमः कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मङ्गलं भगवान् शम्भुर्मङ्गलं वृषभध्वजः मङ्गलं पार्वतीनाथः मङ्गलायतनौ शिवः आराधिकं च समर्पयितः हस्ते पुष्पाण्यादाय यज्ञेन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन्नाते अनाकं महिमानः सजन्त्रयत्र पूर्वे साध्याः सन्ति देवाः शरणं तरुणेन्दुशेखर शरणं मे गिरिराजकन्यका शरणं पुनरेवताउभौ शरणं नान्यदुपैमि दैवतं श्रीशाम्ब सदाशिवदेवेभ्यो नमो नमः चरणकमले मन्त्रपुष्पाञ्जलिं च समर्पयितः प्रार्थयितः आवाहनं न जानामि न जानामि तवार्चनं पूजाञ्चैव न जानामि क्षमस्व परमेश्वरः स्वस्त्यस्तु ते कुशलमस्तु चिरायुरस्तु गोवाजिरस्तु धनधान्यसमृद्धिरस्तु ऐश्वर्यमस्तु बलमस्तु रिपुक्षयोस्तु वंशे सदैव भवतां हरिभक्तिरस्तु भगवन्निश्वरेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः त्र्यम्बकं मजाभे सुखं दिम्पुष्टिभद्रं मधुपार्गमिव वन्दनान् मृत्योर्मुक्षीयमां ददात् सद्योजातं प्रबध्यामि सद्योजाताय वै नमो नमः भवे भवेनाधिपवे नमस्वमहं भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः फलविकरणाय नमो बलविकरणाय नमो भलाय नमो बलप्रमदाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्योतघोरेभ्यो घोरघोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां
ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोधिपतिर्ब्रह्म शिवो मे अस्तु सदाशिवं शिवं शंकरं शान्तं शिवात्मानं शिवोत्तमं शिवमार्गप्रणेतारं प्रणतोऽस्मि सदाशिवं त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रियायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं मल्लिकादिशकं धीमि भगवत्यादीनि वै प्रभोः मया हृतानि पुष्पाणि पूजात्तं प्रतिगृह्यताम् ॐ या प्रीर्या अपलाकपुष्पायाश्चापुष्पिणीः बृहस्पतिप्रसूतास्थानो मुञ्चन्तं हसः त्वमेव मातापिता त्वमेव त्वमेव बन्धुश्च समेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देवा नमः पार्वतीपतये हर हर निराजनं समाभासं रविपुत्रं दिवाकजं छायामातं सम्भूतं तं नमामि सनिश्चर शान्तं शाश्वतं प्रमेव नथं निर्वाणशान्तिप्रदं ब्रह्मा शम्भो वरेन्द्रसेयुनिशं वेदान्तवेद्यविभुं रामाख्यं जगदीश्वरं सुरगुरो मायामनुष्यं हरि वन्देऽहं करुणाकरं रघुवरं गोपालचूडामणि ब्रह्मा मृळयतिपुरान्धकारी वारुं शशि भूमिश्वरभद्रश्च दुरश्च शुक्रशनिराहु केतु सर्वे ग्रह शांति गुरुभ्रंतु निवेद्यं निवेद्यामि गायत्री मंत्रमो क्षणं मा निर्मुद्रायां मह नाभ्या आसीनं दरिक्षकं शेषो देवो समवर्तता पदभ्यां भूमि सहस्रोद्रा तथा लोकान् अकल्पयन्न ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ज्ञानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा प्रभागोष्ठं समर्पयामि रुद्रागोष्ठं समर्पयामि मध्यमानं समर्पयामि मुखप्रक्षालनं समर्पयामि हस्तप्रक्षालनं समर्पयामि करवर्तनार्थे चन्दनं समर्पयामि दिवम् अर्पयामि दिवं दर्शयामि नैवेद्यं नैवेद्यामि ऋणदक्षिणां समर्पयामि नमः पार्वतीपतये हर हर महादेव हर Thank you. Thank you. Thank you.
લગભગ 200 વર્ષનો ઇતિહાસ લખેલો છે અને પણ 400 વર્ષથી અહીંયા બાનિયન કોમ્યુનિટી અમારા શેખ સાહેબ છે એમની કોમ્યુનિટી 400 વર્ષથી અને બાનિયન કોમ્યુનિટીનું એક સપનું છે સાહેબ તમને એક મિનિટ આપો તો આખું બેકગ્રાઉન્ડ તમને આપી દઉં લગભગ 500 સભ્યો છે મહાજન વેપારીઓ છે 70 પેઢીઓ છે 70માંથી લગભગ 15-20 પેઢીઓને 50 પેઢીઓ છે એટલે તો બધાએ સામે અરજી કરી છે રિફંડ સાહેબ અને સુલતાન સાહેબે પાસ કરી કેસે مرور 5-3 اقطع الحركة لا تقطع الحركة Thank you.
सर को बिठा दिया लीगल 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 Modi! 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 Mod